श्री गुरुभ्यो नमः। हरि ओम। आनो भद्राः क्रतवो यन्तु विश्वतो दब्धासो अपरीतास उद्भिदाः देवानो यथा सदमिद्वृधे असन्नप्रायुवो रक्षितारो दिवे दिवे देवानां भद्रासु मतिर्रुजूयतां देवानाग्नो रातिरभिनो निवर्तताम् देवानाग्नो सख्यमुपसेदिमा वयं देवान आयुः प्रतिरन्तु जीवसे तान् पूर्वो यानि विदाहुमहे वयं भगं मित्रमदितिं दक्षमसृधम् अर्यमणं वरुणग्नो सोममश्विना सरस्वती नः सुभगामयस्करतो। हरिः ओम्। धन्यवादाः दुर्गाशरणमहोदयाः। इदानीं समागतानां सर्वेषामपि अतिथीनां छात्राणां श्रोतॄणां स्वागतं विधातुं रसमूर्ति स्वरूपाः भवन्ति अस्माकम् आचार्याः गुरवः मार्गदर्शकाः प्रमोदचन्द्र मिश्र महोदयाः। तेभ्यः निवेदयामि स्ववाक्कुसुमाञ्जलिभिः समागतानां सर्वेषाम् अपि अतिथीनां स्वागतं कुर्वन्तु इति। चतुर्मुखमुखं भोज वनहंस वधुर्मम मानसे राजतं नित्यं सर्वसुत्वा सरस्वती। व्यासश्री व्याख्यानमालायां समुपस्थिताः सर्वे विद्वांसः अस्माकं महत् सौभाग्यं यत् व्यासश्री व्याख्यानमाला पक्षतः सम्प्रति प्रवर्तते 80तमं व्याख्यानम्। समग्र भारतवर्षस्य नहि समग्र विश्वस्य संस्कृतज्ञाः अत्र अस्माभिः सह संयुक्ताः विराजन्ते। एवं भूते महनीये कार्यक्रमे वहन्ति ते सर्वेषां सुपरिचिताः महाकवयः महामहोपाध्यायाः आचार्याः रसेश्वराः हरे कृष्ण सत्पथि महोदयाः। अध्यक्षवर्याणाम् अहम् आदौ स्वागतं व्याहरामि। किं भूतास्ते राजन्ति स्थिरबुद्धयः खलु हरे कृष्णाभिधानाबुधाः अत्राध्यक्षतया विशालहृदया साहित्यसेवा प्रियः जैसामासु विचार पद्धतिरति प्रीति प्रदा सर्वदा नाना शास्त्रवतां सतां मतिमतां तेषां मुहुर्गतम् राजन्ति स्थिरबुद्धयः खलु हरे कृष्णाभिधानाः बुधाः। हरे कृष्णाभिधानाः बुधाः अस्माभिः सह राजन्ति अत्र आध्यक्ष्यं वहन्ति ते स्थिरबुद्धयः स्थितप्रज्ञाः इमे विद्वांसः अत्राध्यक्षतया विशालहृदयाः साहित्यसेवा प्रियाः तेषां विशालहृदयम् अस्माभिः सर्वदा समनुभूतम्। अनेकेषु विश्वविद्यालयेषु जैः कुलपतिपदं स्वीकृतम्। तत्र कथम् अध्यापकाः कथं छात्राः कथं वा विद्वांसः सानन्दाः तिष्ठेयुः तदर्थं तेषां यः कार्यक्रमः पूर्वम् अखिलक्षीकृतः स तु सर्वेषां विदितचर एव। अतः संगच्छध्वं संवदध्वं शम्भो मनांसि जानतां देवा भागं यथा पूर्वं संजानाना उपासते इति भावनां उररीकृत्य जे सर्वैः विद्वद्भिः सह मित्ररूपेण प्रचरन्ति। एवं विशाल हृदयाः सर्वेषां उपकारकर्मणि निरताः पुनश्च साहित्य सेवा प्रियाः तेषां एवं भूतानि पुरस्कृतानि महाकाव्यानि तेषां स्रष्टारः रसशास्त्र विशारदाः हरे कृष्ण सत्पथि महोदयाः
जत्र कुत्रापि वा साहित्यस्य अनुष्ठानं भवति तत्र तेषाम् आदौ एव निमन्त्रणं ते सर्वानेव चमत्कुर्वन्ति स्वकीयया वाण्या तेषा जेषाम् आसु विचार पद्धतिरति प्रीतिप्रदा सर्वदा जेषाम् आचार्याणाम् आसु विचार पद्धतिः यमस्ति प्रतिभा नवनवोन्मेषशालिनी प्रज्ञा जा प्रतिभा जेषाम् सर्वदा न केवलं विराजते अपितु सर्वासु सभासु वयं पश्यामः झटित्येव कथं ते सर्वान् विचारणं समुपस्थाप्य सर्वेषां चेतश्चमत् कुर्वते एवं भूताः आचार्य प्रवराः तेषाम् अहं स्वागतं व्याहरामि कार्यक्रमस्य प्रारम्भे जेषां कण्ठतः किमपि श्रोतुं समग्र भारतवर्षस्य सर्वे साहित्यिकाः सर्वे वयोज्येष्ठाः विद्वांसः सर्वे रसशास्त्र विशारदाः पुनश्च जे तावत् अस्माकं सम्पत्स्वरूपाः छात्राः गवेषकाः उत्कण्ठिताः सन्ति एवं भूतान् अध्यक्षवर्यान् प्राप्य वयं परमानन्दम् अनुभवामः सर्वासु सभासु अद्यापि तथा वयम् आशास्महे अतः राजन्ति स्थिरबुद्धयः खलु हरे कृष्णाभिधाना बुधा अत्राध्यक्षतया विशाल हृदया साहित्य सेवा प्रिया जेषामासु विचार पद्धतिरति प्रीति प्रदा सर्वदा नाना शास्त्रवतां स्वतां मतिमतां तेषां मुहुः स्वागतम् अध्यक्षवर्याणां स्वागतं विधाय सम्प्रति समयः समागतः अस्माकं जे भवन्ति आधार पुरुषाः आचार्याः शान्तिनिकेतनस्य संस्कृत विभागाध्यक्षाः प्रदीपस्वरूपाः अरुणरञ्जन मिश्र महोदयाः विषयस्तु वर्तते रससूत्रम् जः रसः अस्माकम् उच्यते किं भूतोऽयं रसः ब्रह्मास्वाद सहोदरः जः रसः तस्य निष्पत्तिः कथं जायते तस्य सूत्रस्य विमर्शः सम्प्रति भविष्यत्येव अचिरादेव रससूत्रस्य विचारः यदा भरतमुनिना कृतः विभागानुभाव व्यभिचारी संयोगात् रसनिष्पत्ति तदा कोऽयं विभावः कोऽयम् अनुभावः कथं च रसनिष्पत्तिः तद्विषये सम्प्रति वयं किञ्चित् श्रोष्यामः कोऽयम् अभिव्यक्तिवादः रससूत्र विषये महान् विवादः केषाम् आचार्याणां मतेन रसः अभिव्यज्यते केषां मतेन रसः उत्पद्यते एवं रससूत्र विषये महान् विवादः अस्ति तद्विषये विचारणा अपि सुदीर्घा अस्ति महान्तः आचार्याः तद्विषये स्वकीयां विचारणां कुर्वन्त्येव ग्रन्थेषु सम्प्रत्यपि प्रचलति एवं भूतः कश्चित् अपूर्वः विषयः यस्य विचारणम् अद्यापि प्रवर्तते विचारणं प्रारब्धवान् आचार्यः भरतः अस्माकं सूत्रस्य प्रथमः प्रवक्ता तदनन्तरं सर्वे आचार्याः विचारे संलग्नाः उत्पत्तिवाद अभिव्यक्तिवादादि विचारेण तदनन्तरं विचारः न समाप्तः विचारं प्रारब्धवान् आचार्यः मम्मटः साहित्यस्य प्रसिद्धः आचार्यः आचार्य प्रवरः विश्वनाथ कविराजः तथापि विचारः प्रवृद्धः पंडितराज जगन्नाथः ततः अनेकानि मतानि अवतार्य रससूत्रस्य सूक्ष्मेक्षिकया व्याख्यानं विहितवान् किं एतेन समाप्तं नहि तदनन्तरं विश्वप्रसिद्धः आचार्यः अस्माकं गुरुदेवः अस्माकम् अत्र यः कार्यक्रमः व्यासश्री ज्ञानमण्डपे वर्तते तस्य व्यासश्री ज्ञानमण्डपस्य जे महान्तः प्रयोक्तारः सन्ति
अस्माकं बुद्धेश्वर षडङ्गिनः ते जेषां पादतले उपविश्य इदं रसशास्त्रं पठितवन्तः ते भवन्ति आचार्यशेखराः पंडितप्रवराः भागवतप्रसाद त्रिपाठी महाभागाः। तेषां महान् ग्रन्थः वर्तते रससूत्र विचारे रसनिष्पत्ति तत्त्वालोकः। एवं भूतस्य महनीयतमस्य ग्रन्थस्य विचारः कियद्भ्यः वर्षेभ्यः प्रागेव जातः। एतत् प्रमाणयति यत् भरतमुनेः आरभ्य इदानीन्तन कालं यावत् विचार्यमाणः जोऽयं सुदीर्घ परंपरा साक्षिकः विषयभूतः रसनिष्पत्ति तत्व विषयकः तस्य विचारम् अद्य उपस्थापयिष्यन्ति अनेकेषां काव्यानां रचयितारः शान्तिनिकेतन विश्वविद्यालयस्य आचार्य प्रवराः अरुणरञ्जन मिश्र महाभागाः। मम कार्यं तु केवलं स्वागत विधानम्। अहं केवलं एकेन पद्येनापि तेषां स्वागतं करोमि। मिश्राणाम् अरुणाख्यानां रससूत्र विपस्थितां सादरं स्वागतं कुर्वे व्यासश्री ज्ञानमण्डपे। अस्मिन् व्यासश्री ज्ञानमण्डपे एवं भूतानाम् आचार्य प्रवराणां सम्प्रति अस्माकं स्वागतं सुस्वागतम्। अयम् अस्माकं महान् आनन्दस्य विषयः यत् भारतवर्षस्य सर्वे प्रबुद्धाः प्रसिद्धाः रसशास्त्रिणः न केवलम् अपि तु वैयाकरणाः दार्शनिकाः नानाशास्त्रविचारचणाः सम्प्रति अस्माभिः सह संयुक्ताः सन्ति। यः अस्य कार्यक्रमस्य महनीयतमः विषयः। एवंभूतः कश्चित् कार्यक्रमः प्रवर्तते व्यासश्री पक्षतः यत्र सर्वविधाः तलस्पर्शिनः विद्वांसः अंशग्रहणं कुर्वन्ति। तेषां स्वागतं सुस्वागतं कर्तव्यम्। नानाशास्त्रविदां विद्या विनोदैर्लसतां सतां सर्वेषां स्वागतं कुर्वे रससूत्र सभांगणे। नानाशास्त्रविदां नानाशास्त्रविचारणानां वैयाकरणानां दार्शनिकानां साहित्यिकानां नानाशास्त्रविदां विद्या विनोदैः लसतां सतां विद्या विनोदैः एव जे केवलं कालं यापयन्ति एवं भूतानां विद्वत्प्रवणानां सर्वेषां स्वागतं कुर्वे। समग्र भारतवर्षस्य विद्वांसः जैन रससूत्रेण अत्र एकसूत्रेण आबद्धाः सन्ति। सर्वेषां स्वागतं कुर्वे रससूत्र सभांगणे। रससूत्र सभांगणं सम्प्रति वर्तते। तत्र सम्मिलिताः सर्वे आचार्याः नानाशास्त्र विशारदाः नानाशास्त्रविदां विद्या विनोदैर्लसतां सतां सर्वेषां स्वागतं कुर्वे रससूत्र सभांगणे। हरि ओम। धन्यवादाः आचार्याः। यथा भोजनं निर्लवणं स्वाद्यं न भवति तथैव काव्यं विना रसं कदापि स्वाद्यं न भवति। अतः रसस्य अस्ति महत् स्थलं काव्यशास्त्र परंपरायां। रससिद्धाः कवीश्वराः सर्वदा सर्वोत्कर्षेण वर्तन्ते। जयन्ति ते सुकृतिनो रससिद्धाः कवीश्वराः नास्ति येषां यसत्काये जरामरणजं भयम् इति साधुक्तं समालोचकैः। एवं रसस्य वैशिष्ट्यं रसस्य निष्पत्ति प्रकारः कथं भवति इति तदाधारीकृत्य भरतमुनिः एव नाट्यशास्त्रस्य आरम्भे नाट्यशास्त्रे विभावानुभाव व्यभिचारी भाव संयोगात् रस निष्पत्तिः इति विषयम् आधारीकृत्य बहुधा चर्चितवान्। आचार्यैः भिन्न भिन्न प्रकारतया कृतं वर्तते। तं विषयम् आधारीकृत्य अस्माकं व्याख्यानम् इदानीं प्रचलति।
अत्र व्याख्याने आरंभे स्वागत वचोभिः आचार्याणां प्रमोद मिश्र महोदयानां स्वागत वचोभिः कार्यक्रमस्य अयम् आरम्भः इदानीं सञ्जातः। अत्र अस्माभिः सह उपस्थिताः सन्ति अस्माकं मार्गदर्शकाः आचार्याः गुरवः डॉक्टर हरेकृष्ण शतपथी महाभागाः। तेषां प्रबोधनेन कार्यक्रमः सुचारु प्रचलति, अग्रेपि प्रचलिष्यति। इदानीम् अत्र समुपस्थितानां सर्वेषामपि अत्र श्रोतॄणां कृते स्ववचोभिः कृतार्थयन्तु इति अहं निवेदयामि आचार्येभ्यः, हरेकृष्ण शतपथी महाभागेभ्यः। धन्यवादाः सर्वेभ्यः, नमो नमः। नमस्कार। अस्माकं अलङ्कारशास्त्रस्य वा काव्यशास्त्रस्य मुख्यम् आभिमुख्यं यत् तद् विषये बहुभिः आलङ्कारिकैः उक्तं यत् चतुर्वर्ग फल प्राप्तिः, धर्म प्राप्तिः, अर्थ प्राप्तिः, काम प्राप्तिः, मोक्ष प्राप्तिः भवतु। आलङ्कारिकाणां इयमेव धारा, किन्तु परवर्तिनि काले इमां धाराम् अतिक्रम्य बहवः आलङ्कारिकाः उक्तवन्तः यत् काव्यशास्त्रस्य एकमेव मुख्यम् आभिमुख्यं तद् भवति चतुर्वर्गफलास्वादम् अप्यतिक्रम्य तद्विदां काव्यामृत रसास्वादः। काव्यामृत रसेनान्तः चमत्कारो वितन्यते। काव्यस्य यः रसः तस्य रसस्य वा रसामृतस्य आस्वादेन यः अन्तश्चमत्कारः वितन्यते तत्तुल्यः न कोऽपि चतुर्वर्ग फल प्राप्ति जन्यः आनन्दः अपि भवितुं तुलयितुं शक्यते। अतः रसः रसिसारः चमत्कारः, रसः सर्वश्रेष्ठ एव तत्त्वम् अस्माकं आलङ्कारिक परंपरायां, काव्यशास्त्र परंपरायां। संसार विषवृक्षस्य द्वे एव मधुरे फले, एकं मधुरं फलं काव्यामृत रसास्वादः। काव्यानां पठनेन, नाट्यानां संदर्शनेन, काव्यानाम् अनुशीलनेन, कवितायाः श्रवणेन यः आनन्दः भवति सः आनन्दः अपरिकल्पनीयः। नैषधं भवन्तः पठन्तु, मेघदूतं पठन्तु, ऋतुसंहारं पठन्तु, अभिज्ञान शाकुन्तलस्य मंचस्थीकरणं पश्यन्तु वा अभिज्ञानं शाकुन्तलं पठन्तु, तत्र महान् आनन्दः भवति। अद्य अस्माकं महत् सौभाग्यं यत् व्यासश्री परिवार पक्षतः 80तमं व्याख्यानम् आयोज्यते। तत्र विषयः भवति रससूत्र व्याख्यान विमर्शः। रससूत्र व्याख्यानं प्रसिद्धं रससूत्रं भरतमुनिना यत् कृतं तत् भवद्भिः सर्वैः ज्ञायते। विभावानुभाव व्यभिचारी संयोगात् रसनिष्पत्ति। रसस्य व्याख्यानं बहुभिः आलङ्कारिकैः कृतं। कः रसः, कथम् आस्वाद्यते, कथम् आनन्दः प्रददाति रसः, रसस्य मौलिकत्वं, रसस्य परंपरा, रसस्य उत्पत्तिः। रसः सर्वं रसमयं जगदिदम्। अयं यः परिसरः अद्य अस्माभिः परिकल्पितः सोऽपि रसमयः। समग्रं भारतवर्षं रसमयं, विश्वं रसमयं, 14 ब्रह्माण्डम् अपि रसमयं। रसः यदि नास्ति ब्रह्माण्डस्य स्थितिः नास्ति। कीदृशः रसः इति सः अन्यः प्रश्नः। जत्र अत्र यस्मात् स्थानात् अद्य जे आधार पुरुषाः आगत्य तत्व विषये रसनिष्पत्ति व्याख्यान प्रसंगे स्वकीयं बीजभाषणं प्रदास्यन्ति, तत् स्थानं भवति शमेषां रसानां भित्ति स्वरूपम् एकं स्थानं शान्तिनिकेतनम्। शान्तिनिकेतनं नाम
तत्र शान्तरसस्य अयमारम्भः। विश्वकवि रवीन्द्रनाथ ठाकुर महोदयेन इयं चिन्ता कृता यत् शान्तरसं विहाय अन्येषां रसानां परिकल्पनं कर्तुं न शक्यते। हास्य करुण रौद्र वीर भयानकः विभत्साद्भूत शान्ताश्च नव नाट्ये रसा स्मृताः नव काव्ये रसा स्मृताः इति पाठः अधिक समीचीनः। कारणं नवरस रुचिराम इति तेनैव मम्मटाचार्येण उक्तम्। नवरस रुचिराम निर्मितिम् आदधति भारते कवेर्जयति। नवरस शान्तरसः एव एतेषु सर्वेषु रसेषु शान्तरसः मुख्यः रसः। रवीन्द्रनाथ टैगोर महोदयानां साहित्ये करुणरसः विद्यते, शृंगाररसः विद्यते, किन्तु भित्ति भूमि स्वरूपः जः रथः तेन अंगीकृतः सः भवति शान्तरसः। अतः जीवनस्य अंतिम पर्याये समग्र जगतः कृते आनंद वितरणार्थं तेन यत् अनुष्ठानं परिकल्पितं संस्थापितं तत् केवलं शान्तरसमाधारीकृत्य एव। वाल्मीकिः सर्वदा शान्तः, व्यासः सर्वदा शान्तः, कालिदासः शान्तः अन्तः। तदनन्तरम् अन्येषां रसानाम् आविर्भावः भवति। अतः भवन्तः सर्वे अद्य श्रोष्यन्ति अस्माकं नवरसानां लीला एव। सर्वत्र भारतवर्षे समग्र विश्वे एव न केवलं सन्नाम रसानां नवरसानां सन्नां रसानां प्रश्नः केवलम् अस्माकं जीविकायाम् आगच्छति, कदाचित् भौतिक जीवने आगच्छति, किन्तु अस्माकम् आध्यात्मिक जीवने मानसिक जीवने शृंगार हास्य करुणादीनां रसानां सर्वदा एव क्रीडेला भवति। सः भगवान् स्वयं परम ब्रह्म स्वरूपः सच्चिदानंद स्वरूपः जगत कर्ता जगत नियंता जगत पीता जगत विधाता सः रसमयः पुरुषः न रसमयः सः एव। अतः उपनिषत्सूक्तं रसो वै सः न तु रसमयः अपितु रसः साक्षात् रसः। कः सच्चिदानन्दः कः चिन्मयः कः परम पिता कः जगत कर्ता कः जगत विधाता कः जगत नियंता सः रसः। तस्य क्रीडा रास क्रीडा भवति सः भगवान्। अतः ततः एव रसः रसस्य धारा निरवच्छिन्नतया एव प्रचलिता दृश्यते। सः मीमांसकः भवतु जरन् मीमांसकः भवतु कर्कशः तार्किकः भवतु वा तत्र वैयाकरणः भवतु शाब्दिकः शब्दज्ञान विद्या विशारदः वैयाकरणः भवतु वा वेदाभ्यास ब्रह्मास्वादनं कुर्मः। शान्तिनिकेतनः सोऽपि शान्तः, प्रमोदमिश्र महोदयः सोऽपि शान्तः, सर्वे शान्तः, व्यासश्री परिवारस्य सर्वे सदस्याः शान्तः। 80तमं व्याख्यानम् अस्माभिः अद्य आयोज्यते। यथा उक्तं न भारतवर्षे अपितु विश्वस्मिन्नपि विश्वे न एतादृशं व्यासमण्डप सदृशं किमपि मण्डपं किमपि स्थानं किमपि प्लाट्फार्म यत्र निरवच्छिन्नतया एव प्रतिभानुवासरं निरवच्छिन्नतया प्रतिभानुवासरं भाषणं प्रचलति। पुनः काव्यशास्त्रमाधारीकृत्य संस्कृतशास्त्रमाधारीकृत्य प्रतिभानुवासरं तात्पर्यं भवति न केवलं वयं शास्त्राणां चर्चां कुर्मः। कोरोनायाः यदा प्रारम्भः सञ्जातः अस्माभिः अयं निर्णयः गृहीतः यत् प्रतिभानुवासरं भविष्यति। भानुवासरे वेदपाठः भविष्यति, भानुवासरे वेद चर्चा भविष्यति, भानुवासरे एव विद्या चर्चा भविष्यति, भानुवासरे एव
सर्वेषां अनुसंधातॄणां विद्यार्थिनां अध्यापकानां कनिष्ठानां प्रवीणानां तरुणानां तेजसः आवाहनं भविष्यति। किं तत्तेजः? भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सूर्यस्य तेजः वीररसः शान्तरसः सर्वं रस जगतेव तत्र प्रतिष्ठितं भवति। अब कः सूर्यः भवति, कः तेजस्वी भवति? सः तेजस्वी भवति जः रोग निवारकः भवति। आदित्यं भास्कर आरोग्यं भास्करादिच्छेत्। अद्य भास्करवासरः। 80 व्याख्यानानि केवलं भास्करवासरेषु अस्माभिः कृतानि। भवन्तः कथयन्तु, भारतवर्षं त्यजन्तु, समग्र विश्वे व्यासश्री परिवार सदृशम् एकम् अनुष्ठानमस्ति। यत् अनुष्ठान पक्षतः प्रतिभानुवासरम् 80 व्याख्यानानि नहि 80 व्याख्यानानां सम्पादन माध्यमेन भगवतः सूर्यस्य सविदे 80 सहस्रवारम् अस्माभिः प्रणामः निवेदिताः। हे भगवान् सूर्यदेव, हे साहित्य शास्त्रस्य आदिदेव, हे तेजस्विन्, हे महस्विन्, भवतां कृपया विश्वं करुणामुक्तं भवतु। मम दृढ्या विश्वासः भवति यदा अवशिष्टानां 20 व्याख्यानानां समापनं भविष्यति तदा 100तम व्याख्यानानां समापनानन्तरं यथा मयूरस्य कुष्ठरोगस्य निवारणं सञ्जातं विश्ववक्षसः तस्मिन् दिवसे कोरोनायाः निवारणम् अवश्यं भविष्यति इति मम भविष्यवाणी विद्यते। अद्य शास्त्र चर्चा माध्यमेन प्रतिभानुवासरं कथं कोरोनातः मुक्तिर्भविष्यति समग्रं विश्वं तत् समग्रं विश्वमेव द्रक्ष्यति। भवन्तः पुनः 20 व्याख्यानानां सम्पादनं साफल्येन कुर्वन्तु। भगवान् सूर्यदेवः सर्वं पश्यति, अस्माकं परिश्रमः वृथा न भविष्यति। केवलं साहित्यस्य चर्चा न भवति, अलङ्कारस्य चर्चा न भवति, रसस्य चर्चा न भवति, ये चर्चा भवति सर्वस्मिन् दिवसे। उमाकान्तः शान्तिपाठं करोति, दुर्गा निरञ्जन सर्वे एव वेदमन्त्रस्य पाठं कुर्वन्ति। आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं पाप प्रणाशनं व्योमनाथ स्तोनाथ तमोवेदि। सः एव सूर्यः अस्माभिः अभिवन्द्यते। सूर्यः सकलशक्तीनां आधारभूतः, सकलरसाणामपि उत्पत्तिभूतः। सः एव साक्षात् सः सूर्यः सः भवतु। आगच्छन्तु, अस्माकं बहु महत्वपूर्णम् उद्देश्यमस्ति। व्यासः भवति समग्र ब्रह्माण्डस्य विश्वब्रह्माण्डस्य मङ्गलकारकः। सः ज्ञानयज्ञमाध्यमेन सर्वेषां देवानामेव सन्तुष्टिकरणं कृत्वा समग्रं विश्वं सुखमयं रसमयं दुःख तत्र सुखमयमेव कृतवान्, तथा च दुःखस्य निवारणमपि कृतवान्, त्रितापस्य निवारणमपि कृतवान्। साहित्यशास्त्रस्य तदेव लक्ष्यं माध्यमः भवति रसः। यदि रसः नास्ति तर्हि सर्वं शुष्कं भवति, सर्वा सृष्टिः निरसा भवति, निरर्थका भवति, निष्फला भवति, निर्वीर्या भवति। पृथिवी कदा निर्वीर्या भवति? यदा नास्ति। एका नारी निर्वीर्या कदा भवति? पुरुषः निर्वीर्यः कदा भवति? यदा तत्र रसः नास्ति। रसस्तु वीर्यं, रसस्तु शक्तिः, रसस्तु सूर्यः। सूर्यस्य आराधनेन कोरोनायाः मुक्तिर्भविष्यति, अवश्यं भविष्यति। मयूरशतकस्य उदाहरणम् अस्माकं समक्षम् अस्ति। शततम मयूरशतकं शततमश्लोकस्य पाठानन्तरमेव सः साक्षात् मयूरकविः कुष्ठरोगात् मुक्तः सञ्जातः। अतः पुनः अद्य मम प्रार्थना
साहित्य शास्त्रस्य वेद शास्त्रस्य अस्माभिः क्रियते, केवलं भानुवासरे अस्माभिः क्रियते, रविवासरे एतदर्थं क्रियते। अतः रवेः यदा सन्तोषः भविष्यति तस्य सन्तोषस्य फलं सर्वे प्राप्नुवन्तु। पुनः एकवारम् अहं कथयामि, अस्माकं साहित्य जगति ये रसाः सन्ति, भित्तिभूमिः रसः, रसस्य भित्तिभूमिः भवति शान्तरसः। यथा ब्रह्मणः यं सृष्टिः उत्पन्ना, ब्रह्मणः द्वारा यं सृष्टि परिपाल्यते, ब्रह्मणि यं सृष्टि प्रलीयते, तथा शान्तात् सर्वे रसाः उद्भूताः भवन्ति, शान्तेन परिपाल्यन्ते, शान्ते सर्वः प्रलीयते। अतः शान्तिनिकेतनम्। अतः विश्वकवि रवीन्द्रनाथ टैगोर स केवलं विश्वकविः आधुनिक जगति एव संजातः शान्तरसः। अतः अरुणरञ्जन मिश्रः तस्मात् स्थानात्। अरुणरञ्जन मम शुभेच्छा, नववर्षस्य नमस्काराः, नववर्षस्य शुभेच्छा, नववर्षस्य अभिनन्दनम्। आउ भवान् विश्वकवेः स्थानात् आगतः, यथा अस्माकं प्रमोद चंद्र मिश्र महोदय उक्तं, सर्वतः एव जनाः आगताः। लखनऊतः सन्ति, दिल्लीतः सन्ति, पतः सन्ति, पुरीतः सन्ति, उत्कलतः सन्ति, अस्माकं तत्र पश्चिमतः अपि सन्ति, दक्षिणतः सन्ति। भवतु पुनरेकवारं सर्वेषाम् अवगते अहं कथयामि। कविकुलगुरु कालिदास विश्वविद्यालयस्य अस्माकं श्रद्धेय पराग जोशी महोदयः अद्य तस्य भाषणमासीत्, भवतु स नागतवान्, किन्तु पराग जोशी महोदयस्य नाम श्रवणेन मम स्मृतिपथम् आगतः सम्प्रति तस्य विश्वविद्यालयस्य यः कुलगुरुः कुलपतिः अस्याः श्रोतवर्यः डॉक्टर श्रीनिवास बर्खडी महोदयः भवतां सर्वेषाम् अवगते अहं कथयामि। भवन्तः प्रायशः जानन्ति, ते तु सम्प्रति नूतनतया निर्मितस्य अस्माकं केन्द्रीय संस्कृत विश्वविद्यालयस्य राष्ट्रीय संस्कृत संस्थानस्य नूतन कुलपतयः अचिरेण एव भविष्यन्ति। तेषां कृते अपि अद्य व्यासश्री परिवार पक्षतः अस्माभिः अभिनन्दनानि विनिवेद्यन्ते। कविकुलगुरु विश्वविद्यालयस्य अद्य ये प्रोफेसर आचार्यः मम मित्रः सः एव अद्य तस्य आगन्तव्यमासीत्। भवतु अरुणरञ्जनः अपि विद्यते, अतः सर्वेषां सहयोगेन शततम व्याख्यानानां परिपूर्तिः भवतु। विश्वं कोरोना मुक्तं भवतु। सर्वत्र साहित्यम् अलङ्कार शास्त्रं काव्यशास्त्रं विराजताम् इति भगवत्याः सरस्वत्याः चरणारविन्द निकटे मम प्रार्थनां विनिवेद्य विरमामि विस्तरात्। धन्यवादाः, नमस्काराः। नमो नमः। नमो नमः। धन्यवादाः आचार्याः। भवन्तः चतुर्वर्गेभ्यः आरभ्य तत्र शान्तिं यावत् भवताम् उपस्थापनां प्रस्तुय रसस्य बीजवपनं कृतवन्तः। तत्र रसस्य मूललक्ष्यं भवति आनन्दप्रदानम् इति। आनन्दस्वरूपः रसः भवति। साधारणतया पंडितराज जगन्नाथस्य रसगंगाधरं वयं यदा पश्यामः तत्र आनन्दः त्रिविध आनन्दः, यथा पुत्रस्ते जातः, कन्याते गर्भिणी इत्यादि वाक्यश्रवणादनन्तरं मनसि यः आनन्दः उत्पद्यते सः आनन्दः लौकिकः आनन्दः इति उच्यते। अपरः आनन्दः भवति ब्रह्मानन्दः इति। तत्र योगिनः यथा रससन्ततिं सम्प्राप्य रसास्वादनं कुर्वन्ति ब्रह्मणः प्राप्त्यनन्तरं सः आनन्दः भवति ब्रह्मानन्दः। शान्तेः प्रतीकः, शान्तेः लक्ष्यं भवति। तत् शान्तिरस शान्तरसस्य तत् लक्ष्यं भवति ब्रह्मानन्दस्वरूपः इति। तत् अपरः आनन्दः भवति ब्रह्मास्वाद सहोदरः इति। तत्र लौकिकः आनन्दः अपि न भवति, पुनश्च तत्र ब्रह्मानन्दः अपि न भवति। किमर्थम् इत्युक्ते ब्रह्मानन्दः कदाचित् विरक्तेः जायते।
परन्तु काव्ये यः आनन्दः अस्ति सः आनन्दः ब्रह्मास्वाद सहोदरः इति उच्यते। सः आनन्दः रसस्वरूपः भवति। तैत्तिरीयोपनिषदि उच्यते रसो वै स्वः रसं येवायं लब्ध्वा नन्दी भवति इति। यथा जीवात्मा तत्र रसं लब्ध्वा परमात्मानं लब्ध्वा आनन्दी भवति, तथैव रसम् आस्वाद्य सहृदयः आनन्दी भवति इति ब्रह्मास्वाद सहोदरः अयम् आनन्दः इति साहित्यदर्पणकारस्य विश्वनाथस्य श्लोकोद्वयात् ज्ञायते। सत्त्वोद्रेकादखण्डस्व प्रकाशानन्दचिन्मयः विद्यान्तरस्पर्शशून्यः ब्रह्मास्वाद सहोदरः। ब्रह्मास्वाद सहोदरः इति उक्तः अत्र। लोकोत्तर चमत्कार प्राणः कैश्चित् प्रमातृभिः स्वाकारवत् अभिन्नत्वेन अयम् आस्वाद्यते रसः। स्वाकारवत् अयम् आस्वाद्यते इति अभिन्नत्वेन आस्वाद्यते इति उच्यते। अत्र अष्टौ विषयाः उक्ताः। एकः विषयः अस्ति सत्त्वगुणोपेतः रसः। द्वितीयः विषयः भवति अखण्डः विभावादि समूह लम्बनत्वात् एकः इति उच्यते। अपरः भवति आनन्दमयः आनन्दस्वरूपः रसः, ज्ञानस्वरूपः रसः, स्वतः प्रकाशमानः रसः, विद्यांतर संपर्करहितः रसः। यदा रसास्वादः क्रियते तदा समीपे किं घटते तत् न अनुभूयते। अतः विद्यांतर संपर्करहितः रसः। पुनः ब्रह्म साक्षात्कार सदृशः रसः, न ब्रह्म साक्षात्कारः इति उच्यते। अलौकिकः आश्चर्य जीवन रूपः रसः। आश्चर्य इत्युक्ते चमत्कारः एव प्राणभूतः अत्र रसे वर्तते। एवं सामग्रिकतया यदि अस्माभिः रसस्य चर्चा क्रियते तथा यथा वेदान्ताधिकारी नित्य नैमित्तिक काम्य कर्मणि प्रवृत्तः सन् परमात्मानम् अधिगच्छति, तथैव काव्यशास्त्र पठनं कृत्वा वाच्यवाचक लक्षण कृतश्रमः काव्य तत्त्वार्थज्ञः एव तं रसम् आस्वादयितुं शक्नोति। तथा यत् शब्दार्थ शासन ज्ञानम् अत्रेणैव न विद्यते सदु काव्यार्थ तत्त्वज्ञैरेव केवलम् इति तत्र विश्वनाथेनापि उक्तम्। अपि च अयं रसः आनन्दमयः सुखम सचेतसाम् अनुभवः प्रमाणं तत्र केवलं करुणरसः तु दुःखमयः भवति, अद्भुतरसः तु विस्मययुक्तः भवति। अथवा अन्यत्र अन्येषु रसेषु भिन्नभिन्नतया आस्वादनं क्रियते। तत्र शोकः करुणः इति एवं प्रकारेण तत्र स्थायी भावाः वर्तन्ते। तर्हि कथं तत्र आनन्दमयः इत्यस्मिन् सन्दर्भेऽपि चर्चा बहुधा रसस्य विषये कृता। विचार विमर्श परंपरा क्रमे यदा आस्वाद्यते रसस्य प्रतीतिः कथं भवति, केन प्रकारेण भवति, कुत्र भवति इति सन्दर्भं पुरस्कृत्य तत्र रससूत्रस्य उद्भावना कृता। व्यभिचारी संयोगात् रस निष्पत्तिः इति। विभावः कः, अनुभावकः, व्यभिचारी भावः कः, तत्र संयोगः कथं भवति, संयोगाद अनन्तरं निष्पत्तिः कथं भवति, कुत्र भवति। ये काव्यं पश्यन्ति सहृदयाः प्रेक्षकाः भवन्ति, तेषां हृदये रसस्य निष्पत्तिः भवति, उत ये तत्र नाटकादिकम् नाटकादिषु अभिनयं कुर्वन्ति तत्र रसस्य उत्पत्तिः भवति, अथवा अन्यत्र कुत्रापि इति रसस्य निष्पत्तिं पुरस्कृत्य महान् विचारः तत्र साहित्यग्रन्थे प्राप्यते। अयं विचारः इदानीं प्रस्तूयते आचार्यैः अरुणरञ्जन मिश्र महाभागैः। तत्र इमे अरुणैः रञ्जयन्ति इति कारणात् अरुणरञ्जनाः भवन्ति। प्रकाशैः तत्र इमे एव रञ्जयिष्यन्ति। यथा तत्र पंडितराज जगन्नाथः वदति कथं भग्नावरणा चिद्विशिष्ट रत्यादिरेव रसः इति। अस्माकं हृदये तत्र आवरणयुक्तः कश्चन स्थायीभावः, तत्र स्थायीभावाः नवप्रोक्ताः, ते स्थायीभावाः सर्वेषां हृदये वर्तन्ते। अस्माकं हृदयेऽपि वर्तन्ते, अन्येषां सर्वेषां सकलजनानां हृदये ते स्थायीभावाः वर्तन्ते, परन्तु तत्र आवरणयुक्ताः। यथा कश्चन दीपकः घटेन आवृत्तः वर्तते, घटस्य तत्र निवारणं यदा जायते दीपकः स्वयं प्रकाशितः भवति, सन्निहितान् पदार्थान् अपि प्रकाशयति। तथैव तत्र दीपकस्य प्रकाशः
तत्र स्थायी भावान् अन्यान् सर्वान् अपि रसेन सह प्रकाशयति इति कारणात् तत्र भग्नावरणाचिद्विशिष्टरत्यादिरेव रसः इति रसगङ्गाधरकारस्य तत्र वचनमस्ति। इदानीं सः एव प्रकाशः अरुणरञ्जनः इति अरुणरञ्जनरूपेण उपस्थिताः आचार्याः शान्तिनिकेतनतः समागताः। यथा अस्माकम् आचार्यैः गुरुपादैः उक्तं यत् शान्तिनिकेतनतः इमे समागताः। शान्तिनिकेतनम् इत्युक्ते शान्तेः निकेतनं ब्रह्मणः निकेतनं तद्वर्तते। ब्रह्मास्वाद सहोदरं कारयितुं समागताः सन्ति अरुणरञ्जनमिश्रमहाभागाः। तेभ्यः निवेदयामि यत् स्ववचोभिः रसतत्त्वस्य समुपस्थापनं कुर्वन्तु। सहृदयान् सहृदयान् सर्वान् अपि अत्र श्रोतृगणान् प्रोत्साहयन्तु, प्रमोदयन्तु इति निवेदयामि पुनः पुनः आचार्येभ्यः। ओम सुधा समुद्रांत हृदयमणि द्वीप संगूढ़ विल्वाटवी मध्य कल्पद्रुमा कल्प कादंब कांतार वासप्रिय कृति वासप्रिय सर्वलोकप्रिय देवी तुभ्यं नमो देवी तुभ्यं नमो देवी तुभ्यं नमः। श्री परिवारस्य 80तम व्याख्यान सभावसरे मंचस्थाः सभापतयः परमाचार्याः डॉक्टर प्रमोद चंद्र मिश्र महोदयाः, परममाननीयाः परमाचार्याः ब्रह्मर्षयः महामहोपाध्यायाः, अस्य अनुष्ठानस्य मुख्य मार्गदर्शकाः हरे कृष्ण शतपथी महोदयाः, अस्य परिचालकाः षडंगी महोदयाः, बंधु दास महोदया च, प्रिय मित्रं लखनऊ विश्वविद्यालयतः समागताः आचार्याः अशोक शतपथी महोदयाः, अन्ये च सर्वे बन्धवः श्रोतारश्च निमन्त्रिता अतिथयश्च। अस्मिन् विषये सर्वस्मिन्नेव स्थाने नाम ज्ञानस्थानेषु वयं पश्यामः यत् व्याख्या अत्यन्तं कृता। विषयस्मिन् मयापि पृष्ठात्मकः आङ्ग्लप्रबन्धः विलिखितः, अस्मिन्नेव मम ग्रन्थे सः प्रबन्धः विद्यते, किन्तु विषयस्य अभ्यन्तरे प्रवेष्टुं समयस्य आवश्यकता अस्ति। समयसीमानुक्रमं किञ्चित् वक्तुमीहे। प्रथमम् एवं वक्तुमीहे यत् रससूत्रस्य परम्परा भरतात् प्रारभ्यते इति निश्चप्रचं वक्तुं न शक्नुमः। भरतः स्वयं नाट्यशास्त्रे बहूनां पूर्वनाट्याचार्याणां नामोच्चारणं करोति। आदिभरतः शिव पार्वती ब्रह्मा स्वाति नारदः कोहलः वात्स्यः शाण्डिल्यः धूर्तिलः यश्च दन्तिल इति नाम्नापि प्रसिद्धः, तण्डुः नन्दी कश्यपः बृहस्पतिः शङ्खकुट अस्मकुटः शातकर्णी इत्यादयः बहवः पूर्वाचार्याः भरतात् प्रागपि सन्ति। अतः एतेषां मन्ये विचारमन्थनं कृत्वा भरतेन नाम सूत्रम् उपस्थापितं नाट्यशास्त्रस्य षष्ठाध्याये। रससूत्रस्यापि उपरि यदा चर्चा प्रारभ्यते इदमपि स्मर्तव्यं यद् विभावानुभाव व्यभिचारी संयोगाद् रसनिष्पत्तिः इति न रसस्य लक्षणम्।
रसस्य आविर्भाव विषये किमपि तत्र सूत्रे उच्यते, परन्तु तत्र सूत्रे रसस्य लक्षणं नोच्यते। भरतः रसलक्षण विषये कुत्र कुत्रचित् ईषदिषत् स्पृशति। सप्तमे अध्याये नाट्यशास्त्रस्य सः वदति, नाम बुधाः वागंग सत्वोपेतान् काव्यार्थान् भावयन्ति, तत् काव्यार्थो रसः। अतः अर्थः रसः स्वीकरोति, काव्यार्थः रस इति सः स्वीकरोति। एतस्मात् स्थानादेव परवर्ती समये अभिनवगुप्तेन इदम् उपसंहृतिं स्वीकृतं, जद इमाम् उपम जद व्यङ्ग्यार्थः रसः, अन्ततो गत्वा तदेव वाक्यं भवति, अन्तिम वाक्यं व्यङ्ग्यार्थः रसः। आगच्छामः अनन्तरं। तर्हि तत्र भरतेन सप्तमेपि अध्याये पुनः उच्यते, कवेरन्तर्गतं भावं भावयन् भाव उच्यते। अतः भावः एव काव्यार्थान् भावयन्ति, तत् काव्यार्थो रसः। अतः जः अर्थः भावात्मकः स एव रसः इति उच्यते। रसस्य अर्थत्वम् अर्थाकारत्वं स्वयं भरतोऽपि अन्यत्र वदति। यदा सः वदति न हि रसादृते कश्चित् अर्थः प्रवर्तते, अतः तत्र रसस्य अर्थात्मकतापि द्योतिता भवति। स्वयमपि पृच्छति, रस इति कः पदार्थः? उच्यते आस्वाद्यत्वात्। कथं तस्य नाम रस? आस्वाद्य तत्रापि उच्यते। षष्ठे अध्याये 34 कारिकायां सः वदति, भावाभिनय संबद्धान् स्थायी भावांस् तथा बुधा आस्वादयन्ति मनसा तस्मान् नाट्यरसा स्मृता। अतः एतेषु स्थानेषु सः परिष्कारतया अभिनय प्रचोदित भाव एव अथवा भावार्थ एव रस इति सः परिष्करोति। अतः मन्मतेन विभावानुभाव व्यभिचारी संयोगाद् रस निष्पत्तिः इत्यत्र रसस्य निष्पत्तिः भवति विषयः, न रसस्य लक्षणम्। यद्वा भवतु, यद् अस्माकं परम्परायां दृश्यते, अन्ततो गत्वा अभिनवगुप्तस्य मतमेव व्याख्या एव पंडित समाजे स्वीकृता अस्ति, काव्यशास्त्रज्ञाः स्वीकुर्वन्ति। तस्यापि प्रमाणं ददामः। यतः सः अभिव्यञ्जनवादम् अन्ततो गत्वा उपस्थापयति, निष्पत्ति इति शब्दस्य अर्थः भवति अभिव्यक्ति, व्यक्तिर्वा। अतः व्यक्ति व्यक्त इति शब्दान् प्रयुज्य रस प्रसंगे काव्यज्ञाः बहु किमपि परिष्कुर्वन्ति। भरतस्य रससूत्रमेव शब्दान्तरैः मम्मटः तथैव वदति, विभावा अनुभावास्तत् कथ्यन्ते व्यभिचारिणः, व्यक्तः तैर्विभावाद्यैः स्थायी भावो रसः स्मृतः। अतः व्यक्तः इति शब्दः अत्र व्यवहृतः अस्ति। अनेन ज्ञायते यद् अभिनवगुप्तः एव स्वीकृतः अस्ति। तथैव साहित्यदर्पणे विभावेन अनुभावेन व्यक्तः संचारिणो यथा रसताम् एतिरत्यादि स्थायी भाव सचेतसमिति उक्त्वा विश्वनाथोऽपि रसस्य अभिव्यक्तिम् अभिव्यञ्जनवादं स्वीकरोति। तर्हि
मूलं प्रथमं गच्छामः, प्रथमं व्याख्यायाः दिशि प्रथमं गच्छामः। किम् उच्यते तत्र? तत्र इदमपि लक्ष्यकर्तव्यं। जब विभावानुभाव व्यभिचारी संयोगाद् रस निष्पत्ति इति सूत्रे स्थायी भावस्य सूचना न विद्यते। कुत्रचित् पाठान्तरे अस्माकं मातृका तत्र इति शब्देन इदं सूत्रं प्रारभ्यते। तत्र विभावानुभाव व्यभिचारी संयोगाद् रस निष्पत्तिः। अतः एताः मातृकाः सम्यक् इति अहं मन्ये। यतः तत्र इति संयोजेन शब्दस्य स्थायिनी इति अर्थः समागच्छति। स्थायिनी रस निष्पत्तिर्भवति कदा? यदा विभाव अनुभाव व्यभिचारिणां संयोगः भवति। अनेन भावेन यदा वयम् अग्रे गच्छामः, अतः प्रत्येकस्य शब्दस्य संक्षिप्तागमनं कर्तव्यं। तत्र विभाव नाम कः? परंपरासु वर्तते रत्यादि उद्बोधका लोके विभावाः काव्यनाट्ययोः। अतः लौकिक जगति जे रत्यादि स्थायी भावान् उद्बोधयन्ति तेव अलौकिक जगत् भवति काव्यनाट्यानां जगत्। अलौकिक जगति तेव विभावाः भवन्ति। विभावः द्विप्रकारकः वयं जानीमः। आलम्बन विभावः, उद्दीपन विभावश्च। आलम्बनो यमालम्ब्य रसोद्गम तमालम्ब्य रसोद्गमात्। तमेव आलम्ब्य नाम नायक नायिकादीनाम् अभिनयम् आलम्ब्य, नटानाम् अभिनयम् आलम्ब्य रसोद्गमः भवति। अतएव नायकः नायिका वा भवति विभावः, आलम्बन विभावः। उद्दीपन विभावास्ते रसान् उद्दीपयन्ति जे रसानाम् उद्दीपनं कुर्वन्ति। यथा अभिज्ञान शाकुन्तले तृतीयाङ्के मालिनी नदी प्रवहति, शीतलः पवनः प्रवहति, वेतस लताकुञ्जः नाम तत्र एकाकित्वं निर्माति नाम स एव परिवेशः भवति उद्दीपन विभावः। जतः सः शृङ्गाररसम् उद्दीपयति तत्र। पुनरपि कदाचित् अनुभावः कारणस्य कार्यस्वरूप इति वयं जानीमः। नाम दुष्यन्त शकुन्तला वा यदि भवति तर्हि कारणस्य यः कार्यरूपः, विभावस्य यः कार्यरूपः स एव अनुभावः। लोके यः कार्यरूपः सो अनुभावः काव्यनाट्ययोः इति उच्यते शास्त्रे। तथैव व्यभिचारी भाव रसेषु सन्ति इति व्यभिचारिणः। विशेषाद् आभिमुख्येन चरणाद् व्यभिचारिणः स्थायिनी उन्मग्न निर्मग्ना त्रयः त्रिंशद् तद्विधाः। अतः स्थायी भाव यदि समुद्र रूपक भवति तत्र ते उन्मग्न निर्मग्ना भवन्ति। आस्वादन पोषणं साधयित्वा पुनः प्रत्यागच्छन्ति। पोषकत्वेन रसेषु आविर्भवन्ति गच्छन्ति इति ते व्यभिचारिणः। संक्षेपेण वयं विभाव अनुभाव व्यभिचारी इति तेषाम् अवगमनं कुर्मः। रससूत्रस्य या चतुर्धा व्याख्या अस्माकं परम्परायां विद्यते। वस्तुतः मौलिकतया अभिनवगुप्तस्य अभिनव भारती इति टीकायां तेषाम्
आविर्भावः प्रथमतया जातः। तदनन्तरं तस्य प्रख्यापनं मम्मटेन नाम चतुर्थ उल्लासे काव्यप्रकाशस्य कृतः। स एव नाम व्याख्या प्रसंगः अद्य अस्माकं आलोचनीयः। न जाने स्वल्प समयाभ्यन्तरे किं किं वक्तुं शक्नोमि, तथापि प्रथम वादः मतवादः प्रथमा वा व्याख्या भट्टलोल्लटस्य सः उत्पत्तिवादरूपेण नाम्ना प्रसिद्धः अयं भट्टलोल्लटः भवति वेदान्ती स्वीकृत्य तस्मादेव प्रेरणां संगृह्य निष्पत्ति शब्दे उत्पत्ति इति अर्थं गृह्णाति। उत्पत्त्यर्थं गृहीत्वा काव्यशास्त्र परम्परायाम् अन्येपि काव्यज्ञाः रससूत्रम् अवगच्छन्ति। दण्डी यदा वदति काव्यादर्शे द्वितीय अध्याये यद् रतिः शृङ्गारतां गताः तत्र उत्पत्तिवादस्य सुगन्धः प्राप्यते। तत्र वदति अधिरुह्य परां कोटिं कोपो रुद्रात्मतां गतः। तत्रापि दण्डी उत्पत्तिवादमेव स्वीकरोति। अतएव एवं न वक्तुं शक्यते यद् भट्टलोल्लटस्य न कोऽपि समर्थकः आसीत्। तथापि नाम बहु युक्ति वर्तते भट्टलोल्लटस्य पक्षे। सः यदा निष्पत्ति इति शब्दम् उत्पत्ति इति अवगच्छति अध्यासवादं स्वीकृत्य आरोपवादं वा स्वीकृत्य तदा स्थायीभाव विभावयोः यः संयोगः संयोगाद् रसनिष्पत्ति नु अतएव स्थायीभाव विभावयोः यः संयोगः सः कीदृशः संयोगः उत्पाद्य उत्पादक भाव सम्बन्धः स। अतः नाम उत्पादयति कोऽपि स्थायीभावे विभावः रसम् उत्पादयति। स्थायीभाव अनुभावयोः कः सम्बन्धः गम्य गमक भाव सम्बन्धः। यतः अनुभावः तत्र गमयति नाम रसं गमयति स्थायीभावे। अतः अत्र निष्पत्ति शब्दस्य अर्थ अनुभाव प्रसंगे भवति प्रतीति। यथा विभाव प्रसंगे आसीत् उत्पत्ति। स्थायी भाव व्यभिचारिणो यः संयोगः सः किंविधः पोष्य पोषक भाव संबंधः। अतः निष्पत्ति शब्दस्य अर्थः अत्र भवति पुष्टि उपचिति वा। एकस्मिन् एव शब्दस्यापि अर्थ उत्पत्ति प्रतीति उपचितिश्च। रसवादं स्वीकृत्य भट्टलोल्लटः कथं व्याख्याति तद् अवश्यं जतः रूपात्तु रूपकं वर्तते एव मुख्य व्यापार समग्रे रूपक संसारे आरोपः मुख्य व्यापारः न तत्र न गच्छामि किन्तु तद्वारा रामस्य आरोपः भवति। सादृश्य
अभिनयः चतुष्प्रकारकः वयं जानीमः आङ्गिको वाचिकश्चैव चतुर्विधेन अभिनयेन सादृश्योत्पादनं नटरामयोः नटदुष्यन्तयोः न्यायेन एव तद्भवति। पञ्चे अस्माकमेव बन्धु रामरूपेण आविर्भूतः अस्माकं रामज्ञानं भवति तस्मिन्। तत्रापि एव शृङ्गारप्रतीतिः भवति। शृङ्गाररूपेण प्रतीयते। अनेन भावेन अत्यन्तं नाम सः स्वमतं परवर्ती समये यः श्रीशङ्कुकः नैयायिक आगच्छति भट्टलोल्लट अत्र पर्यवसितावान् वा स्वीकृत्य तव व्याख्या प्रचलिता किन्तु एव तर्हि न सर्पः रज्जु इति भ्रान्तिभङ्गो भवति। अनन्तरम् आलोकस्य परवर्ती समये अरे अरे अयं न रामः अयं तु ममैव बन्धुः। एवं तु कदाचित् अस्माकं नाम अनुभवः न अयं न राम आसीत् कदाचित् न। अतएव भ्रान्त्या उपरि आधारीकृत्य भ्रान्ते उपरि कदाचित् न स्वीकृता भविष्यति स्वीकर्तव्या भविष्यति। पुनरपि प्रकृतो रामो तु नास्ति एव। तर्हि यदि प्रकृत रामः नास्ति तस्य च रसः कथं प्रतीयेत? लोल्लट तव मतम् अस्माभिः मूलरामे तर्हि रसं सत्यं भवेत्। सामाजिकस्य च रसानन्द न कदाचित् सः वदति मम रसानन्दः अथ च भ्रान्तिपूर्वकं अतएव प्रत्यक्ष प्रमाणं सामाजिकानां रसानन्दः सत्यम् उपरि आधारित रससूत्रस्य कर्तुम् उचितम्। नाम समालोचना श्रीशङ्कुकः वदति अधामि अनुमितिरेव नैयायिकानां ते अनुमानं त्यक्त्वा अधिकं दूरं गन्तुं न पारयन्ति। भक्त्या एव सः स्वव्याख्यां रसः न स्थायी भाव रूपः रसः न स्वयं न वा स्थायी भावजन्यः रस न स्थायी भावजन्यः किमपि अनुमीयते भो अस्माकं
प्रचलति। तत्र संयोग शब्दस्य अर्थः भवति रसः विभावः। अनेन विभावाः अनुकरण माध्यमेन विभावादिभिः भूत्वा रसत्वम् आप्नुवन्ति। स्थायी भाव यदा अनुमितः भवति सा अनुमितिरेव नाम रसः। सा अनुभूति अपि रसः भवति, अनुमिति माध्यम अनुमानः तत्र अनुमानः अनुमापकः एकी भवन्ति। न रसत्वम् अधिगच्छति इत्यनेन खण्डितम् श्रीशङ्कु द्वारा। अस्माकं रसज्ञानं कीदृश ज्ञानं चतुर्विधं क्या सन्देह सादृश्यं च। रामः एतेभ्यो चतुर्भ्यो भिन्नम् तस्य प्रमाणम्। अस्य समाधानम् एकं न्यायं ददाति चित्रतुरगन्यायः। रामोऽयमिति ज्ञानम् अस्माकं भवति। ज्ञानस्य किं कारणं? चित्रे जः तुरगः जः अश्वः अस्ति प्रकृत अश्व इति यत् ज्ञानं कारणम् अवश्यं ज्ञातुम् इच्छा। अस्मिन् विषये सर्वेपि वदन्ति मठः नाम एतद् विषयम् अस्माकं काव्यानुसन्धानम् एकं कारणं नाम सप्तकारण काव्यानुसन्धानम् एकं कारणं नटं दृष्ट्वा सः राम इति वयं प्रस्तुताः यदद्य काव्यानुसन्धानं नाट्य प्रशिक्षित नटस्य अभिनय कृत्रिम राम प्रकृत रामस्य अतः अभिनयोऽपि कारण विशेषः। पुनरपि गम्यगमक भाव संबंध अत्र वस्तु सौंदर्य बलम नाम कथायाः सौंदर्यम् ईदृक् पृष्ठः भवति यत् मंचे प्रचलति तत् सत्यमिति सः अनुमानं संचालयति। न किन्मीयमान विलक्षणः रत्यादि अयं नाम दार्शनिकः चिन्तकः केवलं भावः रसाः भवन्ति वरम् अनुमीयमान विलक्षणाः रसाः भवन्ति इति अस्य मतम्। वासना नास्ति तर्हि अवश्यम् अतएव वासना संस्कार नाम आस्वादनेच्छा आसीत्
एव नटे रामस्य अनुमानं भवति। एवं भावे विषयमिदम् अधिकं परिष्करोति। व्याख्याने यद्यदस्ति तत्रापि विद्यते। यतः प्रसंगः समागच्छति, कोऽपि शास्त्रीयः प्रसंगः अकाव्यिक, यदा कोऽपि कवि लिखति वैयाकरणानां उपदेशं कदाचित् न स्वीकरोतु। नाम अनुमान तत्त्वं तत् न सहजेन अन्यैः गृहीतमस्ति। इदानीं समालोचना प्रचलति, मूलरामे यदि रसः, वयं तु वदति श्रीशङ्कुक यत् मूले रामे रसः अस्ति, अत्र तर्हि सामाजिकानां कथम् आनन्दः? स्थायी भाव रतिरस्ति, मूले रामे यदि अस्ति तर्हि सामाजिकानां पुनरपि आस्वादन विषयः विषयः हस्ते एव अस्ति, तर्हि अनुमानस्य का आवश्यकता भवति भो इति समालोचना। पुनरपि अभ्यन्तरं गच्छामः। तस्य साधनत्वं प्रमाणयति। यतः अयं न अनुमानो एव, मूलतः अयं न अनुमानः। कथं? सर्वे हेतवः कृत्रिमाः, सर्वं किमपि सर्वे कृत्रिमाः वर्तन्ते मञ्चे, न सम्यक् भवति। पुनरपि न भवति, हेत्वाभासो भवति। हेत्वाभास अनुमानस्य विजय वैजयन्ती अनेन प्रदर्शिता अनुभूयते। अनुमित आनन्दः न आनन्दः, अनुमित आनन्दः कदाचित् न आनन्दः। रसानन्दः अत्र समागतः अस्ति, तर्हि प्रत्यक्षरूपेण सामाजिकाः वस्तुतः कथम् आनन्दं प्राप्नुवन्ति? कदाचित् अनुमानस्य अनुभूति कदाचित् न अनुमानस्य फलम्। नाम व्याख्या, इयं व्याख्या न। यदि सः आनन्दः परवर्ती तर्हि दर्शकरूपेण अस्माकं नैराश्यं भवेत्। अतएव यः आनन्दः रसः रतिरासीत्, अभिनयेन यः रसः सचपि नटे, सः रसः अपि नटे नास्ति, सामाजिके एव तिष्ठति। अतः सामाजिकानाम् अधिकार विषये गच्छति सांख्यदार्शनिकः भट्टनायकः। मुक्तिवादं वयं पश्यामः यत् भट्टलोल्लटस्य भवतु
भट्टनायकस्य वा श्रीशङ्कुकस्य वा भवतु न हृदयग्राह्यम् स्वस्य समुपस्थापयति जतः सः सांख्यदार्शनिकः भोग एव पुरुषस्य भोगाय एव प्रकृति प्रसारिता भवति अव्यक्तात् व्यक्ता भवति अतः भोग भवति मूललक्ष्यम् पुरुषस्य भोगम् यः पुरुषः भोगम् अतिक्रामति प्रकृतिपुरुषयोः भेदं जानाति तस्यैव मुक्तिर्भवति इति सांख्यशास्त्रे कथितमस्ति। किन्तु भोगः प्रथमतया प्रकृतिप्रसारस्य मूलं लक्ष्यम्। अतएव संयोग शब्दस्य अर्थः अत्र भोज्य भोजक भाव संबंधः। निष्पत्ति शब्दस्य अर्थः भवति भुक्तिः। अयं यः जनः भट्टनायकः वस्तुतः अयम् एव नूतनं दिक् प्रदर्शयति यं परवर्ती काले अभिनवगुप्त स्वयं अनुसरोति किन्तु अनुसरति इति न स्वीकरोति एवं भवति अस्माकं तस्य लेखनात् ज्ञायते। तर्हि सामाजिकस्य एव प्रत्यक्षानन्द प्राप्तिर्भवति आस्वादन भुक्ति माध्यमेन। रसः न मूलरामे रसः न सामाजिके अप्रत्यक्ष व्यापार गम्य नाम अनुमान गम्य परंतु सामाजिक स्वयमेव स्वस्य स्थायी भावात् एव रसम आस्वादयति। अभिज्ञान शाकुन्तले उच्यते अस्माकं हृदये जन्म जन्मान्तरं यावत् स्थायी भावाः नित्यं संसरन्ति भावस्थिराणि जननान्तर सहृदानि। प्रत्येकस्य हृदये रतिर्हासश्च शोकश्च क्रोधोत्साहो इत्यादिकाः सर्वे स्थायी भावाः तिष्ठन्ति। तेषाम् आस्वादनं व्यापारत्रयेण भवति। अविधा व्यापार भावकत्व व्यापारः भोजकत्व व्यापारश्च। अविधा व्यापारस्तु सर्वैः ज्ञातो एव परन्तु भावकत्व भोजकत्वयोः उद्भावनम् अनेन भट्टनायकेन कृतमस्ति। तर्हि नाम भावकत्व व्यापारः भवति जनरलाइजेशन साधारणीकरणम्, भोजकत्व व्यापारः भवति रेलिश थ्रू सत्वोद्रेक तत्तु आस्वादनमेव। अनेन भावेन भट्टनायकः तत्र बहु किमपि विद्यते सर्वं न वच्मि। भावकत्व व्यापार माध्यमेन आवरणभङ्गः भवति। आवरणभङ्ग तत्त्वं यदा पंडितराजेन समुपस्थापितं कस्य आवरणस्य भङ्गः तत्र भवति इति विषये पंडिताः अपि कदाचित् भ्रान्ताः भवन्ति। मयापि इदं श्रुतं यत् अज्ञानरूपक आवरणस्य भङ्गः तत्र भवति इति केचित् पंडिताः कथयन्ति। तन्न तत्र वस्तुतः यः आवरणभङ्गः भवति सः रजोरूपकस्य तमोरूपकस्य आवरणस्य भङ्गः तत्र भवति येन सत्त्वस्य उद्रेको स्यात्। रजस्तमोभ्याम् अस्फुटं मनः सत्त्वमिहोच्यते
तदा एव सत्वस्य जागरणादेव सामाजिकः आत्मनि आत्मानमेव आनन्दरूपेण आस्वादयति। स एव रसानन्दः ब्रह्मास्वाद सहोदर इति ततः उच्यते। तत्र प्रकृतं पश्यामः, प्रेक्षालये कोऽपि दर्शकः उपविष्टः अस्ति, यदि तस्य मनः सत्त्वगुणाविष्टं तत्र सः निद्राति, तर्हि तत्र प्रेक्षापटे किं प्रचलति स अनुभवितुं न समर्थः। अतः रसानन्द केन भावेन भवेत्। यदि तस्य मनः रजोगुणाविष्टः, मनसि कस्योपरि बहु क्रोधं करोति, इतः गत्वा तस्योपरि नाम अवश्यम् आक्रमणं करिष्यामि इति चिन्तयति, तर्हि तस्य मनः तत्रैव चलति। प्रेक्षापटे यत् परिदृश्यते सः तन् न पश्यति, तस्य अनुभवः नास्ति, तस्य आनन्दमपि सः न नेतुं पारयति। केवलं सत्त्वस्य उद्रेकेन सः नायकेन सह भवतु नायिकया सह वा भवतु तस्य साधारणीकरणं भवति। तदा सः स्वयं दुष्यन्तो भूत्वा शकुन्तलया विहरति। अतएव तस्य भावकत्व व्यापारस्य प्रभावात् परं भोजकत्व व्यापार द्वारा सह विहारस्य आनन्दं नयति। सामाजिकानाम् आसन्दिकायां सह उपविष्टः, किन्तु मनः इदानीं दुष्यन्तत्वं गतः। अतएव भावकत्व व्यापारेण भोजकत्व व्यापारेण च सः आत्मास्वादं करोति। आनन्दः अभ्यन्तरे एव अस्ति, आत्मनि एव अस्ति। आवरणभङ्गः अभिनय माध्यमेन अभवत्, सत्त्वस्य जागरणम् आत्मनः अभूत्। अतएव आत्मनि एव दुष्यन्तं दृष्ट्वा सः आनन्दितो भवति। वस्तुतः आवरणभङ्ग प्रसङ्गः अत्यन्तं रहस्यमयः। अस्योपरि अपि अधिकः शोधः करणीय अस्ति। अभिनवगुप्तः आगत्य यदा स्वस्य अभिव्यञ्जनावादम् उपस्थापयति, तदा सः बहुशः भट्टनायकम् अनुसरति, किन्तु भावकत्व व्यापारः भोजकत्व व्यापारः एते शब्दाः तेन न स्वीकृताः, केवलं नाम परिवर्तनं विदधाति। अभिनवगुप्त वदति भट्टनायकं यद् विभावादि जनित चर्वणात्मक आस्वाद रूप प्रत्यय गोचरतापादनमेव यदि अभ्युपगम्यते एव। भवन्तः यदि चिन्तयन्ति यद् विभाव इत्यादि जनित यः चर्वणामय आस्वाद रूपः प्रत्यय गोचरता तस्य स्वीकरणं यदि भावनं भावकत्व व्यापार विषय वदति, तर्हि ओमिति ब्रूमः। तदेव सः भट्टनायकः वदति। अतएव अत्र शर्तस्य आवश्यकता नास्ति, स्पष्टतया वद हे भट्टनायक, यद् वदसि तत् सत्यम्।
इति नोक्त्वा एवं भावेन सः भट्टनायकस्य मतवादं स्वीकरोति, किन्तु तस्य भावकत्व भोजकत्व इत्यादिकं न स्वीकृत्य भट्टनायकस्य भावकत्व व्यापारं सः साधारणीकरणमिति वदति। तस्य भोजकत्व व्यापारं व्यञ्जना व्यापार रूपेण स्वीकरोति। व्यञ्जना व्यापार रूपेण स्वीकृत्य सः वदति यद् व्यङ्ग्यार्थ एव रसः। यः दर्शकः व्यङ्ग्यार्थं ज्ञातुं पारयति, अत्र व्यङ्ग्यार्थ रसयोः नाम अभेदत्वं यत् अभिनवगुप्तेन विहितं मया प्रथमादेव उक्तं यत् तत्तु भरतस्य वाक्यादेव। सः अपि वदति यद् अर्थ एव रसः, नाम तत्र वाक्यत्रयं वाक्यचतुष्टयं वर्तते, मया तत् सर्वम् उच्चारितं, यत्र स्वयं भरतः वदति यद् अर्थ एव रसः, भावप्रसङ्गे वदति, यदा रसस्य लक्षणं सः विदधाति। अतः तस्मादेव प्रेरणां संगृह्य अयं जनः परिष्कारतया वदति व्यङ्ग्यार्थ एव रसः, व्यञ्जना व्यापारेण सः व्यङ्ग्यार्थः आस्वाद्यते। इदानीं तर्हि अभिव्यञ्जना शक्त्या रसास्वादः इति तेन स्वीकृतः। यत्पर्यन्तं व्यङ्ग्यार्थः न प्राप्तः दर्शकेन, स दर्शकः तत्पर्यन्तं मूढः आनन्दायोग्यः। यदा तत् तेन अवगतः, यदा सः रसः अथवा सः अर्थः व्यङ्ग्यार्थः तेन अवगतः, स एव अर्थः आस्वादरूपः। अर्थप्राप्ति मात्रेणैव आस्वादः, क्षणान्तरमेव तत्र भेदः नास्ति, समयभेदः नास्ति। यदि व्यङ्ग्यार्थ एव स्वयं आस्वादरूपः, अर्थं गृहीत्वा आनन्दिताः तस्मिन्नेव समये, तर्हि अभिनवगुप्तमतेन व्यङ्ग्यार्थ बोधं रसमिति जानीमः, आस्वादमिति जानीमः। किन्तु मन्मतेन तु भट्टनायकस्य चिन्तनं तलस्पर्शी। कथं? बोधस्य एव अत्र व्यङ्ग्यार्थ भिन्नत्वात्। व्यङ्ग्यार्थः भिन्नः, बोधः भिन्नः। यतः बोधस्य व्यङ्ग्यार्थ भिन्नत्वं वर्तते, अतएव केवलं बोधस्य एव आस्वादमयत्वम्। अतएव यदुच्यते भट्टनायकेन तत्तु अधिक समीचीनम् अनुभूयते। अस्योपरि पंडिताः भिन्नं भिन्नं मतम् उपस्थापयिष्यन्ति, किन्तु यद्वा भवतु, यन्मया प्रागेव उक्तं मम्मटेन विश्वनाथेन व्यक्त व्यक्त इति बारम्बारं शब्दोऽयं तैः उच्चारितः, अतएव ते सर्वे अभिनवगुप्तस्य समर्थकाः इति स्पष्टः। अभिनवगुप्तस्य रससूत्र व्याख्याने बहु अवदानं विद्यते, अतएव तं नमस्कुर्मः, तस्य अवदानं स्वीकुर्मः। किन्तु भट्टनायकस्य अवदानं कदाचित् न विस्मरणीयम्। एतदेव उक्त्वा विरमामि। वन्दे संस्कृतमातरम्। धन्यवादाः आचार्याः। रघुनाथ पुनः धन्यवादाः आचार्याः। भवन्तः भट्टलोल्लटस्य उत्पत्तिवादतः प्रारभ्य अभिनवगुप्तस्य अभिव्यक्तिवादं यावत् या व्याख्यान परंपरा भरतरससूत्रम् आधारीकृत्य प्रतिपादिता अस्ति, तस्य सम्यक् उपस्थापनं कृतवन्तः।
तत्र भरतस्य रससूत्रस्य व्याख्यानावसरे तत्र भवद्भिः यत्किमपि तत्त्वम् उपस्थापितं तत्सर्वं छात्राणां हिताय उपकाराय च भवति। अपि च यत् गूढं रहस्यम् अत्र निहितं वर्तते बहु सम्यक् सरलभाषया भवन्तः उपस्थापितवन्तः। अत्र अस्माभिः सह समीक्षकरूपेण उपस्थिताः सन्ति अस्माकम् आचार्याः रघुनाथ पण्डा महोदयाः। अहं तेभ्यः निवेदयामि यत् तेपि स्ववचोभिः अस्मान् कृतार्थयन्तु इति। शीघ्र सार्ध भाई से लक्ष्मीधर मीटिंग टा डाकुची आउटे अहम आत्मानं धन्यं मन्ये जतः अहमपि अत्र गृहीतः परन्तु श्रीमद्भिः अरुणरञ्जन महोदय यथा बहुचिन्तनपूर्वकं सम्यक् रूपेण बहुशास्त्रेषु आनीय स्वमतं प्रतिपादितं तत्र मम किमपि मनसि न विचिकित्सा वर्तते अपितु तस्य मतं प्रशंसनीयम् इति मत्वा किमपि अधिकं वक्तुं न उत्सहे यदि स्वतन्त्रतया इदानीम् अपि तथा शास्त्राध्ययनादि द्वारेण यथार्थ रूपेण तत् मतं तु खण्डनस्य प्रसंगो नायाति परन्तु मंडनस्यापि कार्यः करणीयः तथा परिश्रमः सम्प्रति एव मया न कृतम् अतः तस्य जा उक्ति जानि तथ्यानि च समुपस्थापितानि तदेव समीचीनम् अस्ति इत्यहमपि मन्ये इति विरमामि विस्तरात्। बहु शोभनं वयं कृतकृत्याः धन्यवादः सम्यक् अस्ति अयम् उद्यमः अपि प्रशंसनीयः। धन्यवादः धन्यवादाः आचार्याः भवतां वचोभिः वयं सर्वे कृतार्थाः। आचार्याः अरुणरञ्जन मिश्र महोदयाः भट्टलोल्लटस्य उत्पत्तिवादः पुनः श्रीशङ्कुकस्य अनुमितिवादः पुनश्च भट्टनायकस्य भुक्तिवादः अभिनवगुप्तस्य व्यक्तिवादः इति वादचतुष्टयं पुरस्कृत्य व्याख्यानं प्रस्तुतम् आचार्यैः। अत्र विशिष्टतया अभिनवगुप्तस्य व्याख्यानम् अंशतो गत्वा सर्वैः आलङ्कारिकैः स्वीकृतं। तत्र अभिनवगुप्तः तत्र अयम् एवं प्रकारेण साररूपेण अस्माभिः वक्तुं शक्यते यत् लौकिक कार्यं सहकारी कारणं च वर्तते। काव्ये यदा काव्ये नाट्ये वा यदा तेषां प्रतीयते तदा तानि एव अलौकिक विभाव अनुभाव व्यभिचारिणः इति उच्यन्ते। लोके हर्षशोकयोः हर्षशोकौ एव उत्पद्येते परन्तु काव्ये नाट्ये वा सर्वत्र सुखमेव अनुभूयते। रसः अनुभूतेः विषयः अस्ति। तत्र अनुमानं तु कदाचित् बुद्धेः विषयः भवति अतः कदाचित् अनुमानवादः खण्डितः। रसः अनुभूतिजन्यः एव भवति। एतेषां विभावादीनां प्रतीतिः साधारणरूपेण भवति। एतेषु न आत्मीया बुद्धिः न वा परत्वबुद्धिः न च उदासीन बुद्धिः कार्यं करोति। साधारणरूपेण प्रतीतौ विभावादिः सामाजिकस्य हृदि स्थायीरूपेण स्थितानां रत्यादिभावानाम् अभिव्यक्तिः जायते। एवं च यथा सरावादिना पिहितः दीपः सरावादि निवृत्तौ प्रकाशितः भवति तथैव भग्नावरण चिद्विशिष्ट रत्यादि स्थायी भावः एव रसरूपेण प्रकाशितः भवति इति आचार्यैः रञ्जनं कृतं। एतत् सर्वं यथा शर्करा खण्डमरीचादीनां मिश्रणेन पानक रसात् विलक्षणः कश्चन स्वादः अनुभूयते तथैव विभावादिभिः विलक्षणः रसास्वादः रसः अनुभूयते इति अत्र तत्र अस्माकम् अन्तिमः वादः अस्ति। अभिनवगुप्तस्य सः वादः एवम् उपस्थापयति। अयं रसास्वादः सम्पूर्ण शरीरे व्याप्तः ब्रह्मानन्द सहोदरात्मकः अलौकिक चमत्कारकारी भवति। एवं अभिनवगुप्तस्य अयम् अभिप्रायः वर्तते यत् सामाजिकानां हृदि वासनारूपेण स्थितानां रत्यादि स्थायीभावानाम्
अभिव्यक्तिः जायते यदा तदा एव रसास्वादः भवति इति साधारण प्रक्रिया अत्र अस्माभिः स्वीकृता। तत्र यथा भट्टनायकस्य भुक्तिवादौ अवस्थात्रयं तत्र स्वीकृतं, तिस्रः अवस्थाः तत्र स्वीकृताः। आदौ अभिधा भवति, तदनन्तरं भावकत्वव्यापारः भवति, तदनन्तरं भोजकत्वव्यापारः भवति। तत्र अभिधया शब्दार्थयोः अवगतयोः भावकत्वव्यापारेण विभावादीनां साधारणीकरणं क्रियते। साधारणीकरणेन व्यक्तिवैशिष्ट्यादेः अभावो भवति, अतः विभावादेः निर्वैतिकत्वं जायते। ततश्च भोजकत्वव्यापारेण रजस्तमसोः क्षये सत्त्वस्य उद्रेकः भवति, रसः तदा भुज्यते। भोजकत्वव्यापारेण रसः भुज्यते, आस्वाद्यते इति। स च रसः ब्रह्मास्वादसहोदरात्मकः एव वर्तते इति एवं विचारः तत्र प्रस्तूयते। एवं तत्र साधारणीकरण प्रक्रियया रसाभिव्यक्तिः भवति। अभिनवगुप्तस्य मतमिदम् आधारीकृत्य दर्शनमूलं भवति, अपि च मनोवैज्ञानिकं भवति। यथार्थभावेन रसविश्लेषणाच्च अद्यत्वे सर्वैः काव्यतत्त्वज्ञैः अस्य ग्रहणं क्रियते। तत्र कारणान्यथ कार्याणि सहकारिणीयानि च रत्यादेः स्थायिनो लोके तानि च नाट्यकाव्ययोः विभावाः अनुभावाः इति एवं मम्मटः तत्र काव्यप्रकाशे विश्वनाथः अपि विभावेन अनुभावेन व्यक्तसञ्चारिणा तथा रसतामेति रत्यादिः स्थायिभावः सचेतसामिति यथा दध्यादिन्यायेन तत्र रसः स्थायिभावः रसरूपेण परिणमते इति तत्र उच्यते। एवं धनञ्जयेनापि क्रीडतां मृण्मयैः यद्वत् बालानां द्विरदादिभिः स्वोत्साहः स्वदते तद्वत् श्रोतॄणाम् अर्जुनादिभिः विभावैः अनुभावैश्च सात्विकैः व्यभिचारिभिः आनीयमानः स्वादुत्वं स्थायिभावः रसः स्मृतः इति धनञ्जयेनापि उक्तम्। एवं अनेकैः आलङ्कारिकैः भरतस्य रससूत्रम् आधारीकृत्य रसास्वादन प्रक्रिया प्रतिपादिता वर्तते। रसास्वादन प्रक्रियया रसस्य स्वरूपमस्ति अस्माभिः ज्ञातुं शक्यते। स्थायिभावः एव रसस्वरूपः भवति, स्थायिभावः एव रसरूपेण परिणमते इति स्थायिभावस्य एव रसत्वमिति बहुधा अङ्गीक्रियते। एवं भवद्भिः साधु उपस्थापितं। वयं सर्वे कृतार्थाः, वयं सर्वे कृतकृत्याः, कृतज्ञाः भवतां समीपे। इदानीं तत्र व्याख्यानस्य अन्तिमसोपाने वयं स्मः। अस्मिन् सोपाने वयं तत्र पूज्यपूजायाः व्यतिक्रमं न कृत्वा समागतानां सर्वेषामपि अतिथीनां श्रोतॄणां तत्र श्रोतॄणां कृते धन्यवादं ज्ञापयितुम् अहं निवेदयामि डॉक्टर ऋषिंगचरण गुरुमहाभागेभ्यः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सभाय नमः। महर्षि व्यासदेव राष्ट्रीय प्राच्यविद्या गवेषणा केंद्र पक्षतः समायोजितायां शतज्ञानदीप व्याख्यानमालायाः साहित्य शृंखलायां भवतां सर्वेषां वन्दनम् अभिनन्दनं करोमि। अस्माकम् अहोभाग्यं यत् अस्माकं सभापतयः तथा च आधारपुरुषाः यथा रसदुत्तम अत्र प्रतिपादिताः वयं सर्वे आनन्दिताः। अत्र किमपि वक्तव्यं नास्ति। अस्माकम् आधारपुरुषाः यथा रसतत्त्वम् अत्र प्रतिपादितवन्तः वयं सर्वे आनन्दिताः। सोमनाथ अग्रजाः अपि एतेपि उक्तवन्तः। अतः अत्र निवेदयितुम् इच्छामि, सर्वदा मम आदर्शपुरुषाः कंठे वाग्देवी विराजिताः। तत्र साहित्यशास्त्रे उडुनाथ सदृशाः अलंकार शिरोमणयः महामहोपाध्यायाः आचार्याः हरेकृष्ण शतपथी महोदयाः एते सर्वदा अस्मान् मार्गं दर्शयन्ति। एते सर्वदा अस्माकं मार्गदर्शकाः सन्ति, प्रेरकाः सन्ति। अतः एतेषां विषये केवलमात्रं वक्तुं शक्यते शास्त्रनिष्ठश्च तत्त्वज्ञ धर्मनिष्ठो विवेकवान् राजते भारते कश्चित् हरे कृष्ण महागुरुः। अतः प्रणतिपुरस्सरं कार्तज्ञं निवेदयामि।